ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 4 श्लोका 4। अस्फुटे वपुषि ते। अस्फुटे वपुषि ते। अस्फुटे वपुषि ते। प्रयत्नतः प्रयत्नतः प्रयत्नतः। अस्फुटे वपुषि ते प्रयत्नतः। अस्फुटे वपुषि ते प्रयत्नतः। अस्फुटे वपुषि ते प्रयत्नतः। धारयेम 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 धिषणां धिषणां धिषणां। धारयेम धिषणां धारयेम धिषणां धारयेम धिषणां। मुहुः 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 मुहुर्मुहुः मुहुर्मुहुः मुहुर्मुहुः। धारयेम धिषणां धारयेम धिषणां धारयेम धिषणां। मुहुर्मुहुः मुहुर्मुहुः मुहुर्मुहुः। धारयेम धिषणां मुहुर्मुहुः धारयेम धिषणां मुहुर्मुहुः धारयेम धिषणां मुहुर्मुहुः। अस्फुटे वपुषि ते प्रयत्नतः अस्फुटे वपुषि ते प्रयत्नतः अस्फुटे वपुषि ते प्रयत्नतः। धारयेम धिषणां मुहुर्मुहुः धारयेम धिषणां मुहुर्मुहुः धारयेम धिषणां मुहुर्मुहुः। अस्फुटे वपुषि ते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः अस्फुटे वपुषि ते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः अस्फुटे वपुषि ते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः। तेन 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 भक्तिरसं भक्तिरसं भक्तिरसम् अन्तः आर्द्रताम् अन्तः आर्द्रताम् अन्तः आर्द्रताम् अन्तरार्द्रताम् अन्तरार्द्रताम् अन्तरार्द्रताम्। तेन भक्तिरसमन्तरार्द्रताम् तेन भक्तिरसमन्तरार्द्रताम् तेन भक्तिरसमन्तरार्द्रताम्। उद्वहेम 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 भवत् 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 अङ्घ्रिचिन्तका अङ्घ्रिचिन्तका अङ्घ्रिचिन्तका। उद्वहेम भवत् अङ्घ्रिचिन्तका उद्वहेम भवत् अङ्घ्रिचिन्तका उद्वहेम भवत् अङ्घ्रिचिन्तका। तेन भक्तिरसमन्तरार्द्रताम् तेन भक्तिरसमन्तरार्द्रताम् तेन भक्तिरसमन्तरार्द्रताम्। उद्वहेम भवदङ्घ्रिचिन्तका उद्वहेम भवदङ्घ्रिचिन्तका उद्वहेम भवदङ्घ्रिचिन्तका। तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका। अस्फुटे वपुषि ते प्रयत्नतः अस्फुटे वपुषि ते प्रयत्नतः अस्फुटे वपुषि ते प्रयत्नतः। धारयेम धिषणां मुहुर्मुहुः धारयेम धिषणां मुहुर्मुहुः धारयेम धिषणां मुहुर्मुहुः। अस्फुटे वपुषि ते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः अस्फुटे वपुषि ते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः अस्फुटे वपुषि ते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः। तेन भक्तिरसमन्तरार्द्रताम् तेन भक्तिरसमन्तरार्द्रताम् तेन भक्तिरसमन्तरार्द्रताम्। उद्वहेम भवदङ्घ्रिचिन्तका उद्वहेम भवदङ्घ्रिचिन्तका उद्वहेम भवदङ्घ्रिचिन्तका।
तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतो धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतो धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका अस्फुटे वपुषिते प्रयत्नतो धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तका